ईपीजी पाठशालायां भवतां स्वागतम्। अहं शीतलाप्रसाद शुक्लः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे पुराणे इतिहास विभागे सहाचार्यः। अद्य प्राचीन भारतीय इतिहास विषये वयं चर्चां करिष्यामः। अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः मन्वन्तरे शानुकथा निरोधो मुक्तिराश्रयः। सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चेति पुराणं पंचलक्षणम् इति धनहास इतिहासः इति कथ्यते। यास्कमतानुसारेण पुराणं भवति इति पुराणम्। वायुपुराणानुसारेण पुरा अनति प्राचीन काले यह जीवित आसीत्। पद्मपुराणानुसारेण पुरा परंपरां वष्टि कामयते। ब्रह्मांडपुराणानुसारेण पुरा एतत् अभूत्, अर्थात प्राचीन काले एवमासीत्। तत्र एते बिन्दवः सन्ति। इतिहासस्य अर्थः, इतिहासस्य भारतीय अवधारणा, सिन्धुघाटी सभ्यता, उद्भव, वैशिष्ट्यं, पतनं, वैदिक सभ्यता, राजनैतिक व्यवस्था, सामाजिक व्यवस्था। इतिहासस्य अर्थः परंपरा च। निरुक्तस्य वृत्तौ दुर्गाचारेण इतिहास एवमासीत् इति या उच्यते सा इतिहास। अनेन प्रकारेण इतिहास शब्दस्य व्युत्पत्तिः कृता। अतः वास्तविक रूपेण घटितानाम् इतिवृत्तानाम् इतिहासः संज्ञा भवति। भारते इतिहासस्य अवधारणा। केचिद् विद्वांसः भारतीयान् ऐतिहासिक कल्पनाभ्यः अपरिचितान् मन्यन्ते। अलवर्णी महोदयानुसारेण भारतीयः ऐतिहासिक घटना प्रति उदासीनः, तिथिक्रम विषये असावधानः, गल्पभाषिणः च सन्ति। पाश्चात्याः हेरोडोटस् महोदयं निकषं मत्वा तस्मिन्नेव भारतीय इतिहासं निकषयितुमिच्छन् परिणामतः कल्हड़स्य प्रथम भारतीय इतिहास ग्रंथेण मन्यत। तेषां निष्कर्षः इतिहासस्य भारतीय अवधारणायाः अपरिचयेन समुद्भूताः। भारतीय परंपरायां तिथिक्रम घटनानां संकलनमेव इतिहासो न कथ्यते उक्तञ्च। इतिहास प्रदीपेन मोहावरणघातिना लोकगर्भगृहं कृष्णं यथावत् सम्प्रकाशितम्। अधुनापि राजनैतिक इतिहासैः सह सांस्कृतिक, सामाजिक, आर्थिक इतिहासः लिख्यन्ते यो। महाभारत सदृशः सांस्कृतिक इतिहासः क्वचिदन्यत्र प्राप्यते किम्? भारतस्य प्राचीन इतिहासस्य ज्ञानस्य द्विविध स्रोतांसि प्रयुज्यन्ते। प्राथमिक स्रोतांसि, द्वितीयक स्रोतांसि च। प्राथमिक स्रोतासु पुरातात्विकावशिष्टाः यथा मुद्राः, कांस्य, ताम्र, मृण्मूर्तयः, भग्नावशेषाः, अभिलेखादयः गण्यन्ते। द्वितीयक स्रोतासु प्राचीन वाङ्मयस्य विश्लेषणं क्रियते। प्राचीन भारतीय वाङ्मये विशालं वैदिक साहित्यं, पुराणानि, रामायणं, महाभारतं, अर्थशास्त्रं, राजतरङ्गिणी, पिटकादि, बौद्ध साहित्यं, जैन साहित्यं तथैव वैदेशिक यात्रिणां लेखकानां च विवरणानि समाहितानि। ऐतिहासिक ग्रन्थाः रामायणं, महाभारतं, अर्थशास्त्रं, राजतरङ्गिणी, हर्षचरितं, पुराणानि। अनैतिहासिक ग्रन्थाः वैदिकं साहित्यं, बौद्ध साहित्यं, जैन साहित्यं। प्राथमिक स्रोतांसि अधिक प्रामाणिकानि भवन्ति, यतः तेषु मानवीय हस्तक्षेपस्य शङ्का न्यूनतरा वर्तते, परन्तु तत्र अस्पष्टता अपि भवति। मेहरौलीयस्तम्भस्य चन्द्राभिधानराज्ञः विषये तादृशं वैमित्यं विद्यते। मोहनजोदड़ो इति स्थले प्राप्तानि लिङ्गकाराणि पाषाणानि कैश्चित् शिवलिङ्गः मन्यन्ते, अपरैः चतुरङ्गस्य अक्षाः। तथापि सिन्धु-सरस्वती सभ्यतायाः विषये तथैव यौधेयगणानाम् इतिहासलेखनं पुरातत्त्वावशेषैः भवत्। द्वितीयकस्रोतसु मानवीयहस्तक्षेपस्य संभावना वर्तते। प्रायशः सर्वेषु प्राचीनग्रन्थेषु प्रक्षिप्तांशः प्राप्यन्ते, परन्तु येषु विशदता वैविध्यं च भवतः
तथ्या परस्परं निरीक्षितुं शक्यन्ते। वैदिकसभ्यताया इतिहासः मुख्यतया द्वितीयस्रोतसि अवलम्बितः, तथाप्यस्य प्रयोगसमये प्रभूतावधानतायाः पर्याप्तज्ञानस्यापि आवश्यकता भवति। वस्तुतः स्रोतद्वयं प्रतिपूरकं वर्तते। एकतः प्राप्ततथ्या, अपरतः निरीक्षितव्यः। अनेन त्रुटिपूर्णनिष्कर्षाणां सम्भावना न्यूनतरा भवति। यतो हि उभयविधस्रोतसि सबलनिर्बलपक्षा विद्यन्ते। सिन्धुघाटी सभ्यता। सिन्धुघाटी सभ्यता भारतीययूपमहाद्वीपे प्रथमनगरीयक्रान्तिरूपेण स्मर्यते। अस्या गणना विश्वस्य प्राचीनतमसभ्यतासु क्रियते। सिन्धुघाटीसभ्यतायाः उत्खनितप्रमुखस्थलानि हडप्पा, मोहनजोदड़ो, कालीबंगा, लोथल, आलमगीरपुरा, वडगांव, रोपड़, मांडा, दमाबाद, भगवत्र, सुतकागन, सारतुघई। अस्याः संख्या प्रायशः 26 अस्ति, येषु अधिकांशाः लुप्तसरस्वत्याः तटे अवस्थिताः। उद्भवः। अस्योद्भवस्य विषये विद्वत्सु महद्वैमित्यं दृश्यते। केचित् बाह्यजनानां, केचित् स्थानीयानां कृते यस्य विकासस्य श्रेयः प्रयच्छन्ति। एतत्सम्बन्धी प्रमुखाः सिद्धान्ताः निम्नलिखिताः। मेसोपोटामियातः आगतजनेभ्यः निर्माणं, द्रविणोत्पत्तिः, आर्योत्पत्तिः, क्रमिकविकासः। वैशिष्ट्यम्। अत्र उन्नतनगरनिर्माणयोजना अदृश्यत। प्रायशः नगराणि द्विधा विभक्तानि, दुर्गक्षेत्रे, निम्ननगरक्षेत्रे च चतुरङ्गस्याकारे नगरनिर्माणम् अभवत्। सरण्यः समकोणकर्तन्यः आसन्। जलप्रबन्धस्य उन्नतव्यवस्था दृश्यते स्म। सम्पूर्णनगरेषु नालिकानां व्यवस्था दृश्यते स्म। नगरीकरणस्य आधारः व्यापार एव आसीत्। फैलका, बहरीन, मेसोपोटामिया, मध्य एशिया विशिष्ट व्यापारिक सहयोगिनः आसन्। आंतरिक व्यापारोऽपि समृद्धः आसीत्। तकनीकदृष्ट्या अस्या वैशिष्ट्यं दृश्यते। कांस्यनिर्माणस्य ज्ञानमासीत्। हस्तिदन्तानां सूक्तीनां च कार्ये ते सिद्धहस्ता आसन्। गणनाप्रणाल्याः ज्ञानमासीत्। षोडशसङ्ख्यायाः गुणकानां प्रयोगः दृश्यते। नक्षत्राणां ज्ञानस्य सङ्केतः अपि प्राप्तः। तत्र मोहनजोदड़ो इति स्थले प्राप्तविशालस्नानागारात् ज्ञायते सामूहिकतायाः उत्कृष्टा भावना वर्तते स्म। शिल्पज्ञानं प्रशंसनीयमासीत्। प्रस्तरमूर्तिभिः सह कांस्यप्रतिमा अपि निर्मीयन्ते स्म। जनः आभूषणप्रियः आसन्। देवरूपाणाम् उपासनापद्धतिः प्रचलिता आसीत्। मातृदेव्याः, पशुपतिदेवतायाः तथैव मूर्तिपूजा प्रचलने आसीत्। लिङ्गोपासनायाः प्रभावः अधिकः आसीत्। कालीबंगातः 7 अग्निकुण्डानाम् अवशेषः प्राप्तः। मृतकर्मसु समाधिकरणं, दाहसंस्कारः, भूम् अर्पणम् इत्यादयः विभिन्नविधयः प्रचलिताः। सिन्धुसभ्यतानिवासिभिः एका विशिष्टा चित्राक्षरसंयुक्ता लिपिराविष्कृता, परन्तु तस्याः पठनम् अद्यापि सम्भवं नास्ति। मुद्रास्वपि लिप्युत्कीर्णनम् अदृश्यत। पतनम्। उद्भवसदृशं यो अस्याः पतनस्य कारणानि अपि विवादग्रस्तानि, परन्तु प्रायशः 19 ईसापूर्वपर्यन्तं पतनस्य लक्षणानि अस्पष्टानि। पतनस्य कारणविषये विविधविचाराः प्रचलिताः। तेषु प्रमुखाः सन्ति बाह्यक्रमणं, सिन्धुनद्याः जलोत्प्लावः, जलवायुपरिवर्तनम्, आर्थिककारणानि। अद्यापि वृक्षपूजा, पशुपूजादयः विश्वासाः भारतीयधर्मेषु दृश्यन्ते। द्वितीये नगरीकरणे तेषाम् अनुभवाः प्रयुक्ताः। परवर्तिसभ्यतासु सिन्धुसभ्यतायाः प्रभावं दृष्ट्वा एतदेव कथितुं शक्यते एतस्याः रूपपरिवर्तनं सञ्जातं न तु नाशः। वैदिकसभ्यता। वैदिकसभ्यतायाः इतिहासलेखने ऋग्वेदः एव प्रमुखं प्रमाणं वर्तते।
पुरातात्विक प्रमाणान् अत्र स्वल्पता दृश्यते। यद्यपि हड़प्पा परवर्ती स्थलेभ्यः अस्याः साम्य दर्शनस्य प्रयासः कृतः, किन्तु ते संदिग्धाः एव। क्षेत्रम् अस्याः सभ्यतायाः विस्तारक्षेत्रम् अफगानिस्तान्, पंजाब, सिन्ध, राजस्थान, उत्तरप्रदेशस्य किञ्चित् क्षेत्रमासीत्। ऋग्वेदे गङ्गानद्याः पूर्वतः कस्यापि नद्याः नामोल्लेखं न प्राप्यते, परन्तु अथर्ववेदे अंगमगध जनपदयोः नामनी दृश्यते। पंजाबप्रदेशः अस्याः केन्द्रम् आसीत्। ऋग्वेदे पुनः पुनः सप्तसिन्धो प्रदेशस्य गुणगानं कृतम्। आर्याणां मूलस्थानम्। आर्याणामादिदेशविषये विद्वत्सु मतवैविध्यं दृश्यते। प्रायशः पाश्चात्यविद्वांसः तान् बाह्यगतान् यो मन्यन्ते, पारम्परिकभारतीयविद्वांसः स्वदेशीया यो मन्यन्ते। स्वमतानां सिद्धये भाषाशास्त्रस्य, शरीररचनाविज्ञानस्य, साहित्यस्य, भौगोलिकपरिवर्तनस्य च सहायता मनीषिभिः गृहीता। तदनुसारं प्रमुखसिद्धान्ताः सन्ति। भारते पंडित गंगानाथ झा ब्रह्मर्षिस्थानं, डी.एस. त्रिवेदी देविका नदीतटं, डॉक्टर अविनाश चंद्र सप्तसिंधु प्रदेशं तथा स्वामी दयानंद सरस्वती त्रिविष्ट प्रदेशं तेषां मूलस्थानं प्रतिपादितवन्तः। बालगंगाधर तिलक महोदय तत्स्थानं ध्रुव प्रदेशं, मैक्स मूलर महोदय मध्य एशियां, विलियम जोन्स, गाइल्स, पेनका, नेहरिंग प्रभृत विद्वांसः यूरोपस्य विविधस्थानानि आर्याणां मूलस्थानं मन्यन्ते स्म। परन्तु अस्मिन् विषये प्रोफेसर राजबली पाण्डे महोदयस्य मतं द्रष्टव्यम् अस्ति। सम्पूर्णभारतीयसाहित्ये संकेतमपि न प्राप्यते यस्मात् आर्याणां बाह्यगमनसिद्धिर्भवेत्। भारतीयानुश्रुतौ जनश्रुतौ वा अस्य गन्धोऽपि न प्राप्यते यदार्याणां पितृभूमि धर्मभूमिर्वा इतः बाह्यस्था आसीत्। राजनीतिक व्यवस्था। राजा राजनैतिक व्यवस्थायाः प्रमुखः आसीत्। तस्य सहायतायै पुरोहिता, सेनापति, ग्रामणिः चासन्। ग्रामणी ग्रामस्य मुख्यः आसीत्। राजा समिति सभा नाम्नीभ्यां संस्थाभ्यां नियन्त्रितः आसीत्। राज्ञः निर्वाचनं, निष्कासनं, पुनर्निर्वाचनम् आभ्यां क्रियते स्म। राजनैतिक व्यवस्थायाः मूलाधारे गृहमासीत्। तस्य स्वामी कुलपतिः अवर्तत। कुलसमूहः ग्रामः, ग्रामसमूहः विशां समूहः जनः आसीत्। ग्रामपतिः ग्रामणी, विशामध्यक्षः विस्पतिः, जनप्रधानः राजा आसीत्। राज्ञः त्रीणि प्रमुखकार्याणि आसन्। युद्धे सेनापतित्वं, प्रशासन संबंधी कार्येभ्यः उत्तरदायित्वं, न्याय संबंधी कार्याणि, सामाजिक व्यवस्था। परिवारः पैतृक प्राणाल्याधारितः आसन्। गृहपते आज्ञा अविचारणीया आसीत्। विश्वामित्रेण 50 पुत्राः बहिष्कृताः। स्त्रीणां दशा उत्तमा आसीत्। कन्याः उच्चशिक्षां गृह्णन्ति स्म। राजसु बहुविवाहापि अवर्तन्त। जनाः दुग्ध दधि घृतादीनां सेवनं कुर्वन्ति स्म। मांसप्रियाः च मांसानि भक्षन्ति स्म। गौहत्या जघन्या आसीत्। धार्मिक सामाजिक समारोहाः, रथधावनम्, अश्वधावनं, सङ्गीत इत्यादयः द्यूतानि मनोरञ्जनाय प्रमुखसाधनानि आसन्। वेदाध्ययनमध्यापनस्य श्रेष्ठा व्यवस्था आसीत्। ध्वनिस्वर वाक्शुद्धतायाः विषये विशेषध्यानं दीयते स्म। उत्तरवैदिककालपर्यन्तं वर्णव्यवस्थायाः जनमाप्यभूत्। पुरुषसूक्तस्य ब्राह्मणोऽस्य इति मन्त्रः वर्णव्यवस्थायाः आदिस्वरः मन्यते। आर्थिक व्यवस्था। अर्थव्यवस्थायाः मूलाधारः कृषिः, पशुपालनं चास्ताम्। कृषिकार्ये वृषभानां प्रयोगः भवन्ति स्म। कूपकुल्या नालिकादीनां प्रयोगः सिंचनकार्ये भवति स्म। शकन, करीष, नामन उर्वरक द्वयस्य प्रयोगः भूमेः उर्वराशक्तिं प्रावर्धत। व्रीह्यौ
सरसप् तिल माषादयः उत्पाद्यन्ते स्म। कर्मार चर्मकार वस्त्रकाराणां कार्याणि समुन्नतदशायामासन्। निष्क नाम स्वर्णमुद्रा प्रचलने आसीत्। धार्मिक विश्वासः जनाः प्रकृतेः विभिन्नरूपाणि समाराधयन्त। इन्द्राग्निसोमवरुणदेवैः सह पृथिव्यै उषसः आराधना प्रचलिता आसीत्। ते एकेश्वरवादस्य मुख्यविचारात् परिचिताः आसन्। जानन्ति स्म एकं सद्विप्रः बौद्धा वदन्ति। तेषां धर्मवृत्तिः प्रवृत्तिमार्गी आसीत्। शुद्धाचरणे चरित्रशुद्धौ अतिसत्कारे दानशीलतायाम् औदार्येषु च विशेषेण ध्यानं दीयते स्म। उत्तरवैदिककालः उत्तरवैदिककाले नगराणां साम्राज्यानां च स्थापना अभवत्। राज्ञः पदस्य महत्त्वम् अवर्धत। राज्यकर्मचारिणां संख्यायामपि वृद्धिः अदृश्यत। तैत्तिरीय ब्राह्मणानुसारं येषां संख्या 12 आसीत्। पुरोहिता राजन्यः महिषी बाबावतः परिवृक्तः सूतः सेनानी ग्रामणी छता संगृहीता भागदुध अच्छावाप एते रत्नयः कथ्यन्ते स्म। महाकाव्यकालः रामायणं महाभारतं च भारतीयवाङ्मये आर्षकाव्यरूपेण प्रथितौ। वाल्मीकिरचितं रामायणं 24 संहिता तथैव महाभारत 100 संहितारूपेण विद्यते। काव्यद्वयस्य मूलसमयः बुद्धकालात् पर्याप्तपूर्वम् इति विद्वद्भिः मन्यते। संकलनकालः कश्चिदपि स्यात्, परन्तु अनयोः वर्णितसभ्यतानां कालः प्राचीनतरयोः। यतोहि महाकाव्यानाम् अनेकपरम्पराः बुद्धकालात् नूनं पूर्ववर्तिन्यः द्रष्टव्याः। नियोगप्रथायाः उपस्थितिः, देवजातीनां वर्णनं, मनुष्याणां देवैः राक्षसैः सह सम्बन्धः, तत्कालीनराजनीतिकव्यवस्था अस्मिन् काले वैदिकप्रथानां परिवर्तितरूपमेव दृश्यते। अतएव कालोऽयं पृथक् अध्ययनीयः। महाजनपदकालः महाकाव्योत्तरकाले भारतवर्षे विशालजनपदानाम् उपस्थितिः दृश्यते। येषु नैके महाकाव्यकालेऽपि वर्तमानाः आसन्। बौद्धग्रन्थे अङ्गुत्तरनिकाये 16 महाजनपदानां सूची प्रदत्ता। अंगः, मगधः, काशी, कोशलः, वज्जिः, मल्लः, चेदिः, वत्सः, कुरु, पाञ्चालः, मत्स्यः, शूरसेनः, अस्सकः, अवन्ती, गान्धारा, कम्बोजः। एतद् अतिरिक्तं कतिपय स्वतन्त्रजनपदानां स्थितिरपि अवर्तत। यथा शाक्यजनपदः, मौर्यगणः, कोलीयगणः, भगगणः, कालामगणः इत्यादयः। नवीनधर्माणाम् उदयः ईशापूर्व 6 शताब्द्यां तत्कालीन सामाजिक आर्थिक राजनीतिक कारणात् धर्मसुधाराय अनेके प्रयत्नाः अभवन्। यैः 300 नवीनविचाराः समुत्थिताः। येषु 2 प्रमुखौ आस्तां जैनधर्मः, बौद्धधर्मः। जैनधर्मस्य प्रमुखसिद्धान्ताः सन्ति सृष्टे अनादित्वम्, ईश्वरे अविश्वासः, आत्मनः अमरत्वे विश्वासः, अहिंसा, सत्य, अस्तेय, ब्रह्मचर्यापरिग्रहानाम्ना पंचमहाव्रतानां पालनं, गृहस्थेभ्यः पंचाणुव्रतानाम् उपदेशः। अणुव्रतः पंचमहाव्रतेभ्यः अभिन्नः सन्ति। केवलं तादृशं कठोरत्वमत्र न दृश्यते। मोक्षप्राप्तये सम्यक् दर्शनं, सम्यक् ज्ञानं, सम्यक् चरित्रमिति त्रिरत्नानां व्यवस्था इत्यादि। बौद्धधर्मस्य प्रमुखाः सिद्धान्ताः वर्तन्ते। 4 आर्यसत्यानि: दुःखं, दुःखसमुदयः, दुःखनिरोधः, दुःखनिरोधाय अष्टाङ्गिकमार्गः, 10 शीलाः निर्वाणप्राप्तिसहायकाः शीलाः सन्ति। अहिंसा, सत्यम्, अस्तेयः, अपरिग्रहः, ब्रह्मचर्यः, संगीतनृत्यादीनां त्यागः, अंजनपुष्पसुवासितद्रव्यत्यागः,
अकालाहारत्यागः, सुखदशय्यायाः त्यागः, कामनी कंचनयोः त्यागः, प्रथम पंचशीलः गृहस्थीभ्यः सर्वे भिक्षुभ्यः सन्ति, वेद यज्ञ बलिषु अविश्वासः, कर्मवाद पुनर्जन्मसु विश्वासः, बौद्धोत्तर कालः। बुद्धस्य पश्चात् चंद्रगुप्त मौर्यस्य मध्यवर्ती निकाले भारते राजनीतिक स्थिरतायाः वातावरणम् आसीत्। जनपदेषु विभक्तः देशः पारस्परिक संघर्षे रतः आसीत्। कालान्तरे मगध साम्राज्यस्य अन्यान् जनपदान् प्रायशः विलीयत, परन्तु पश्चिमोत्तर सीमनि वैदेशिकाक्रमणैः देशस्य वातावरणम् उद्विग्नम् आसीत्। अस्य कालस्य इतिहासः शीर्षकद्वये लिख्यते। मगध साम्राज्यस्य उदयः, वैदेशिक आक्रमणानि। मगध साम्राज्यस्य उदयः ईशापूर्व पंचम शताब्द्यां हरेकवंशस्य प्रसिद्धः नरेशः बिम्बसारः राज्यं करोति स्म। अयम् अंगराज्यम् अधीनं करोत्। कौशल वैशाली मद्रदेशानां राजकन्याभिः विवाहं कृत्वा स्वराज्यं सुदृढं कृतवान्। तस्य पुत्रः अजातशत्रुः वैशालीगणराज्यं मगधे सम्मेलयत्। तस्य पितृहन्ता पुत्रः उदयनः अपि विजेता महत्वाकांक्षी च आसीत्। उदयनस्य पश्चात् अनिरुद्धः मुण्ड नागदासकाः सिंहासनारूढः अभवन्। नागदासकं पदच्युतं कृत्वा शिशुनागः राजा अभवत्। शिशुनागः अवन्तिकोसलराज्यानि मगधे सम्मेलयत्। पाटलीपुत्रस्य स्थाने राजगृहं राजधानीमकरोत्। शिशुनागस्य पश्चात् कालाशोकः राजा अभवत्। तस्य काले द्वितीया बौद्धसङ्गतिः समायोजिता। अस्य वंशस्य अन्तिमः शासकः पञ्चनकः आसीत्, यं महापद्मनन्दः छलेन अमारयत्। महापद्मनन्दः निम्नकुलोत्पन्नः आसीत्। कलियुगराजवृत्तान्तानुसारेण सः शैशुनाग, इक्ष्वाकु, पाञ्चाल, काशी, हैहय, कलिंग, अस्मक, कुरु, शूरसेनादिवंशानां मूलोच्छेदनम् अकरोत्। पुराणानामनुसारेण तस्य पार्श्वे 10 पद्मसम्पत्तिरासीत्। सः मगधराज्यस्य प्रभूतं विस्तारं करोत्। महापद्मस्य अष्टपुत्रेषु ज्येष्ठः सुमाल्यः घनानन्दः इति बिरुदेन विख्यातः। तं मारयित्वा चन्द्रगुप्तः चाणक्यस्य सहायतया मौर्यसाम्राज्यं स्थापयत्। वैदेशिकानि आक्रमणानि 2630 ईशापूर्वे सिकन्दरस्य नेतृत्वे यवनाक्रमणकारिभिः देशः आक्रान्तः। सिकन्दरः स्वपितुः फिलिप् नृपस्य हत्यायाः पश्चात् 20-वर्षीये वयसि मकदूनिया राज्यस्य सिंहासनमारूढवान्। अश्वकानां प्रतिरोधस्य निराकरणं कृत्वा सः तक्षशिलां प्राविशत्, यत्र आम्भे नृपः तस्य स्वागतं करोत्। झेलम नद्याः पारे पर्वतकराज्यमासीत्। तस्य पर्वतकस्य वीरतायाः लोमहर्षणयुद्धस्य वर्णनं यवनलेखकैः विस्तरेण कृतम्। तद्युद्धे भाग्यवशात् सिकन्दरः विजयम् अलभत्। पर्वतकस्य पराजयस्य कारणं वर्षपूरितं जलं, दीर्घरथानां प्रयोगः, विशालधनुषां प्रयोगे बाधाः चेत् उल्लिख्यन्ते। आश्चर्यस्य विषयोऽस्ति सिकन्दरस्य महत्ता आक्रमणस्य विषये भारतीय उपपुराणानि ग्रन्थाश्च मूकः यो विषयेऽस्मिन् आर्सी मजुमदारस्य मतं द्रष्टव्यम्। पर्वतकः लघुजनपदमात्रस्य राजा आसीत्। तस्मिन् विजयः न महत्त्वपूर्णः आसीत्, न उल्लेखनीयः। एष यवनलेखकानां पक्षपातयो दृश्यते। ऐक्यस्य भावे, नेतृत्वाभावे, साधनाभावे अपि पश्चिमोत्तरप्रान्तस्य वीरराज्यैः क्रूरनिर्दयसिकन्दरस्य सामुख्यं यादृशं कृतं तत्सर्वथा प्रशंसनीयम्। यवनाक्रमणनिर्मितपरिस्थितिषु कतिपयवर्षेरेव मौर्यः चन्द्रगुप्तः मगधसाम्राज्यस्य ध्वजं सिन्धोः पारे
अपि उदतोलयत्। प्राचीन भारते इतिहास विषये चर्चा संजाता। प्राचीन भारतीय संस्कृति सभ्यता, वैदिक सभ्यता, सिंधु घाटी सभ्यता तथा च उत्तरवैदिक काला, काव्यकाला, महाजनपद काला अथ च जैन बौद्ध धर्म विषये वयम् अधीतवन्तः। धन्यवादः।